श्रीसरस्वती द्वादशनामस्तोत्रम्। सरस्वती त्वयं दृष्ट्वा वीणा पुस्तकधारिणी हंसवाहन समायुक्ता विद्यादानकरी मम। प्रथमं भारती नामं द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं च हंसवाहिनी पञ्चमं जगति ख्यातं षष्ठं च वागीश्वरी तथा कौमारी सप्तमं प्रोक्तम् अष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्य प्रसन्ना परमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती। इति श्री सरस्वती द्वादशनामस्तोत्रं सम्पूर्णम्।